కళ్యాణోత్సవాన్ని మనకు కలిగినటువంటి అవకాశాన్ని ప్రశాంతముగా ముఖ్యముగా అర్చకులు ఏమి చేస్తున్నారు? జగతోస్య వెంకటపతేర్విష్ణు పరాం ప్రేయసి తద్వక్షస్థల నిత్యవాస రసికాం తత్క్షాంతి సంవర్ధిని పద్మాలంకృత పాణి పల్లవయుగాం పద్మాసనస్థాం శ్రియం వాత్సల్యాది గుణోజ్వలాం భగవతి వందే జగన్మాతరం. సర్వవిఘ్నోపశాంతయే శుద్ధృతవక్తాక్షపరిసజ్జాపరిష్ఠితం విఘ్నం నిఘ్నంజదదం విశ్వక్షేణం సమాక్షయే. గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తే శ్వేతవరాహకల్పే వైవస్వతమన్మంతరే కలియుగే ప్రథమ పాదే జంబోద్వీపే భక్తవర్షే భక్తఖండే మేరోః అశ్విన్న వర్తమానే వ్యవహారకే చాంద్రమానేన ప్రభవాది సత్య సంవత్సరాణాం మధ్యే శ్రీక్రోధీ రామ సంవత్సరే ఉత్తరాయణే శిశిర ఋతు फाल्गुनमासे कृष्णपक्षे सप्त पंचम्यायां वासरः वासरस्थो मंगलवासरस्थायां शुभ नक्षत्र शुभयोग शुभकरण अश्विनी नक्षत्रयुक्तायां शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां श्याम शुभतिथौ श्री भगवताज्ञाया भगवत्कैंकर्य रूपं श्रीमन्नारायण प्रेक्षितं श्री भोग श्रीनिवास समेत श्री पद्मावती दिव्य श्री चरणारविंदयोः राजराष्ट्र अवृज्यत्तं लोकक्षेमामृज्यत्तं सर्वेषां महाजनानां क्षेमस्यैरवेद विजयारोग्याष्ट ऐश्वर्यावृज्यत्तं धर्मार्थकाममोक्ष चतुर्विलफलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थं मनोवाञ्छिताफलपूर्णफलसिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्री चरणारविन्दयोः प्रातःकाल कल्याणोत्सवांग आचार्यमुखेन कारयिष्ये। हरिः ओम्।
कृत्वा कृतगृण्डणयत्ते पवित्रमर्चिषि अग्निविदितमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन चायतं ब्रह्म पुनीमहे वैश्वदेवी प्रति देव्यागातयस्य भुक्तिस्तनवो वीतपृष्ठाः तया वदन्तस्य धमाद्येषु वयज्ञस्यामपतयोर्हीणां वैश्वानरो रत्नभिर्मा पुनातु वातप्राणेन शिरोपजो भूः द्यावा पृथिवीपै सापयोभिर्तावरे यज्ञीयमापुरीतां बृहद्भिः सवितस्तुभिः वरिष्ठैर्देवमन्वभिः यज्ञे रक्षैः पुनः हिमान देवा पुनदाय नापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणायदं ब्रह्म पुनीमहे यः पावमानीरध्येते ऋषिभिः साम्भृत् अगण्डसं सर्वगं सपूतमस्नाति स्वधीतं मातरिस्वना पावमानीर्य अध्येते ऋषिभिः सम्भृत् अगण्डसं तस्मै सरस्वतीदहे क्षीरकं सर्पिर्मधुदकं पावमानी स्वस्त्येनेः दुगाहि पयस्वतीः ऋषिभिः सम्भृतोऽर्थः ब्राह्मणे प्रमृतकं हितं पावमानीर्तिचन्द्रः इमल्लोकमथो अमुङ्गामान् समर्थेन्द्रः देवीर्देवैः समाभृताः पावमानी स्वस्त्येनेः सुदुगाहि घृतश्चितः ऋषिभिः सम्भृतोऽर्थः ब्राह्मणे प्रमृतकं हितम् येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यपुनन्तु माम् प्राजापत्यं पवित्रं चतोऽध्यापकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्मपुरीमहेन्द्रस्सुनेति सह मा पुनातु सोमस्वस्त्यावरुणः समीक्ष्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदः मूर्जयन्त्या पुनातु भूर्भुवस्वः तच्छञ्जोरावृणीमहे गातुं जिज्ञाय गातुं जिज्ञपतये देवी स्वस्तिरस्तिनः स्वस्तिर्मारुडेभ्यः ऊर्ध्वञ्जिगादिभिर्जन्नोऽस्तु द्विपदे सिञ्चतुष्पदे ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम् तन्नो देवीर्भिष्टाय आपो भवन्तु पीतये संजोरभिश्रावन्तु नः ॐ अग्निर्नः शत्रून् प्रत्येतु विद्वान् प्रातिदहन्नभिजस्तिमरातिं सचेनां मोहेतु परेषां दिरहस्तां गणवज्जातवेदाः यूयं ग्रामारत ईदृशे स्थाभिप्रेतामृतसहध्वम् अमी मृडन्वसापो नाथिता इमे अग्निर्त्ये एषां दूतप्रत्येतो विद्वान् अमित्रसेनां भगवन्नस्मान् शत्रो यतिमभि युवन्तानिन्द्रवृत्रहन्नग्निश्चादहतं प्रति प्रसूत इन्द्रप्रवता हरिभ्यां प्रदे वज्रः प्रमृणन्ने एतशत्रून् जहि प्रतीचो अनोजपरा आचो विश्वक्सत्यङ्ग्रोणिः चित्तमे एषाम् इन्द्रसेनां मोहयामित्राणाम् अग्नेर्वातस्यध्राज्जातान् विरोचो विनाशयाम् इन्द्रसेनां मोहयतु मरुतो अग्निन्त्वजासा चक्षुं शग्निरादत्तां पुनारेतु पराचिताम् अग्निर्नो दोतप्रत्येतो विद्वान् प्रातिदहन्नभिषस्तिमरातिं सचित्तानि मोहयतु परेषां निरहस्तां गणवज्जातवेदाः अयमग्निरामो महद्यानि चित्तानि वो हृदि विवोधमत्वोकासप्रवोधमत सर्पताः इन्द्राचित्तानि मोहयन्नर्वाङ्गाकूत्याजराम् अग्नेर्वातस्यध्राज्जातान् विरोचो विनाशयाम् इन्द्रस्येनां मोहयतु इन्द्रस्येन व्याकूतय इन्द्राचित्तानि मोहयन्नर्वाङ्गाकूत्याजराम् अग्नेर्वातस्यध्राज्जातान् विरोचो विनाशयाम् व्याकूतय एषामिताथो चित्तानि मुह्यताम् अधो यदद्येषां हृदि तदेषां परिनिर्जाहि अमीषां चित्तानि प्रतिमोहयन्ते ग्रहाणाङ्गान्यपवे परेः अभिप्रेहि निर्दाह हृत्सुशोकैर्ग्राह्यामित्रां तमसा विद्यशत्रून् असौ यासेना भरतः परेषामस्मानेत्यभ्यो जासा स्पर्धामानाम् तां विद्यतमतापो वृतेन यथेषा पुण्यो अन्यन्न जानात् अतिकृतत् स्वपायः भूवदग्ने व्याजस्वरो दासेव रुचि युञ्जन्तु त्वामृतो विस्तवे एतस आमुन्नाय नमासा रातः ऊयम्
दूरे तत्सन्तामरुषा स इन्द्रमात्स्या आवयन्तु सख्याय विप्रम् यद्गायत्रीं बृहति मर्गमस्मे सौत्रामुण्ड्यादधृषन्त देवाः अभ्यस्त्वा राजा वरुणोऽक्वेत सोमस्त्वाक्वेत पर्वातेभ्यः इन्द्रस्त्वाक्वेत विद्भ्य आभ्यस्येनो भूत्वा विस आपातेमाः श्येनो हव्यन्नायत्वा परस्मादन्यक्षेत्रे अपारुद्धं चरन्तम् अश्विना पन्थां कृणुतां सुगन्ता इमं सा जाता अभिसंवीसध्वं तत्त्वा प्रतिजना प्रति मित्रा आवृषताम् इन्द्राग्नि विश्वे देवास्ते विशिक्षेमामदीधरन् यस्ते हवं विवदत्स जातो यश्च निश्याः अपाञ्चमिन्द्रतं कृत्वा थेममिहावागमयाम् आत्वा आगन्ध्राष्टं तः वर्चसो देहि प्राङ्विशाम्पतिरेकराट् त्वं विराजा सर्वास्त्वा राजन् प्रदिशो क्वयन्तो पसद्यो नमस्यो भवेह त्वां विशो वृणतान् राज्या आयत्वा विमा प्रेषपञ्च देवीः वर्ष्मन् राष्ट्रस्य कगुदिश्रेयस्व ततो न उग्रो विभाज वसूनीम् आप्रद्रावपरमस्य अपरावतस्य वेतेद्याव पृथिवी अच्छत्वायन्त हविनस्त जाता अग्निर्धूतो आजरः सञ्चारातै जायाः पुत्राः समनासो भवन्तु बहुं बलिं प्रति पश्यास उग्रः अश्विनात्वाग्रे मित्रावृणो भाविश्वे देव मरुतस्त्वाक्वयन्तु अथा मनो वसुदेया आयकृणुष्वततो न उग्रो विभाज वसूनीम् आप्रद्रावपरमस्या अपरावतस्य वेतेद्याव पृथिवी उभे स्ता तदयन् राजा वरुणस्तथा आह सत्त्वायमः पत्स उपेतमेहिम् इन्द्रेन्द्रमनुष्या परेहि तं जिज्ञासावरुणैः संविधानः पथ्या आरेवतेर्बोधा विरूपाः सर्वाः सङ्गत्य परीयस्ते अक्रण्ये तास्त्वा सर्वाः संविधानाः पायन्तु समे मृतस्वमना आवसेहाम् आयमागन्तर्णमनिर्बले बलेन प्रवृणन् सपत्नान् ओजो देवानां वय ओटाधीनां वर्चासामाजन्वत्वप्रायावन्ने मयि क्षत्रं वर्णमणे मयि धारयताद्रयम् अहं राष्ट्रस्याभिवर्गे निजो भूयासमुत्तमः इन्नीतधुर्वनस्पतो गुश्चं देवा प्रियं मणिं तमस्मभ्यं सहाजोटा देवादातु भर्तावे सोमस्य पर्णस्तः उग्रमागन्निन्द्रेण दत्तो वरुणेन सृष्टः तं प्रियासं बहुरोचामानो दीर्घायत्वाय सतसा आरदायाम् आमा आरक्षत्पर्णमनिर्मज्ज आरिष्टता आतये यथाहमुत्तरोऽसान्यर्यं न उत संविदाः एधीवा नोरधकाराः कर्मा रायेमा निशिनाः उपस्तेन् पर्णमक्तुं तुं सर्वान् कृण्वभितो जनान् पर्णो ओषितनोपानस्तयो निर्वीरो वीरेण मया संवत्सरस्य तेजसा तेनाबध्नामि त्वामणे पुमान् पुंसः परे जातोस्त्वत्थखाजिरादधि सहन्तु शत्रून्मामकाण्ड्यानहन्वेत्मि ये च माम् ये राजा नो राजकृतः सूताग्रा मञ्जस्थजे उपस्तेन् पर्णमक्तुं तुं सर्वान् कृण्वभितो जनान् पर्णो ओषितनोपानस्तयो निर्वीरो वीरेण मया संवत्सरस्य तेजसा तेनाबध्नामि त्वामणे पुमान् पुंसः परे जातोस्त्वत्थखाजिरादधि सहन्तु शत्रून्मामकान्यानहन्वेत्मि ये च माम् तानस्वत्थनिःश्रोणेः शत्रून् वै बाधतो धातः इन्द्रेण वृत्रघ्नामेति मित्रेण वरुणेन च धास्वत्थ निरभाणो अन्तर्मा हत्यर्णवे एवातान् सर्वान् निर्भङ्धि यानहन्वेत्मि ये च माम् यस्सः मानस्य राजतातः न एव ऋषभः तेन आस्वत्थत्वया वयं सपत्नान् सहिषेमहि स्नात्वेनान्निर्णोदन्मृत्योपासैरमोक्षैः अश्वत्थशत्रून्मामकान्यानहन्वेत्मि ये च माम् यथा आस्वत्थवानस्पत्यानारोहन् कृणुषेधारान् एवा मे शत्रोर्मूर्धानं विष्वग्भिन्धि सहस्वजां ते धराञ्च प्रप्लावन्तान् छन्नानौरेव बन्धानात् ते धराञ्च प्रप्लावन्तान् छन्नानौरेव बन्धानात् न वै बाधप्राणुत्तानां पुनारस्य निवर्तानं प्रेणान्नदे मनसा प्रचित्ते नोत ब्रह्माणां प्रेणान् वृक्षस्य च खाया स्वद्धश्च न दामहे
हरिणश्चारघुष्यदोधि शेरषणे भेषजं सक्षे त्रियं विषाणाया विटोचैनामनेन सत् अनुत्वा हरिणो वृषा पद्भिश्चतुर्भिरक्रमेत् विषा आनेविष्यागुष्पदं ददस्य क्षेत्रियं हृदि अदो यदा वरोचा ते चतुष्पक्षमिवच्छदिः तेन ते सर्वं क्षेत्रियमङ्गेभ्यो नाशयामसि अमूये दिवि सुभगे विदृतो नाम तारागे वृक्षे त्रियस्यामुञ्चदामधमं वाचामुत्तमम् आप इद्वावो भेषजेरापो अमीव जातानीः आपो विश्वस्य भेषजेस्तास्त्वा मुञ्चन्तु क्षेत्रियात् यदा आसुते क्रियमाणायाः क्षेत्रियं त्वा व्यानसे वेदाहं तस्या भेषजं क्षेत्रियं न आशयामि त्वत् अपवासे नक्षत्राणामपवास उषसा मुताम् अपास्मत्सर्वं दुर्भूतमपक्षेत्रियमृच्छत् आयातमित्रादिभिः कल्पामानस्तं वेशयन् पृथिवीमुस्त्रियाभिः अधास्मभ्यं वरुणो वायुरग्निर्बृहद्रास्तं तं वेद्यं दधातु धाता रातिस्साविते जुञ्जूषन्तां प्रजापातिर्निधिपातिर्नो अग्निः त्वष्टा विष्णुप्रजया असंडराणो यजामानाय द्रवेण दधातु प्रणाभस्तपृथिवीभिन्धि आयातमित्रादिभिः कल्पामानस्तं वेशयन् पृथिवीमुस्त्रियाभिः अधात्मभ्यं वरुणो वायुरग्निर्बृहद्राष्ट्रं तं वेश्यं दधातु धाता रातिस्साविते जुञ्जूषन्तामिन्द्रस्त्वष्टा प्रतिहर्यन्तु मे वचाः हुवे देवे मदेतिं सूरापुत्रां तु जातानां मध्यमे स्थाय धातानि हुवे सोमं तवितारण्यमोभिर्विश्वानादित्याम् अहमुत्तरत्वे अयमग्निर्दीदाय दीर्घमेव जातैरिद्धो प्रातिब्रुवद्भिः माथेर्यो गोपा पुष्टपदर्भ आजाद अस्मै कामाजोपागामिनिर्विश्वे वो देवा उपसञ्जन्तु संवो मनांसतं भ्रतासमाकूतीर्णमामसि अमीये विव्रातास्थनतान् वस्तन्नामयामसि अहं गृह्णामि मनसा मनांसि मम चित्तमनो चित्तेभिरेतां मम वसे एषु हृदायानमकृणामि मम यातमनो वर्त्मान एतां गर्षभस्य विषभस्य पिता पृथिवी वास्तधापाकृणता पुनः अश्लेष्माणो अधारयन् तथा तन्मनो न कृतं ऋणामि वध्रविष्कन्धं मुष्टापरोगवामिव विसङ्गे सूत्रे कृगालं तदा बध्नन्ति वेधसाः श्रवस्यं तुष्पं कापवं भद्रं कृण्वन्तु बन्धुराः येन आश्रवस्य वश्चराथ देवा एवासुरभाजया सुनां कपिरे वदोषा नो बन्धुरा कापवस्या च दुष्टे हित्वा भत्स्यामि दोषयिष्यामि काभवम् उदासवोरथा आयव सपथे एभिः सरिष्यथा एकाशतं विष्कन्धानि विष्ठेता पृथिवीमनो तेषां त्वामग्र उज्जाहृर्मणिं विष्कन्धदोषाणं प्रथमा हविजो वासदाधेनुरा भवद्यमे सा न पयस्वती दुहामुत्तारामुत्तरां समां यां देवा प्राजनन्दं जरात्रिं धेनुमुपायतीं संवत्सरस्य पत्नी सानो अस्तु सुमङ्गली संवत्सरस्य प्रतिमां यान्त्वा आरात्युपास्माहे सा न आयुष्पदीं प्रजां रायस्फोटेन संसृजं ततोऽन्यजरतु सा न आयुष्पदीं प्रजां रायस्फोटेन संसृजं इयमेव ताया प्राथमाव्योच्छादास्तुता राजतरति प्रविष्टा महान्तो अस्यां महिमानो अन्तर्वधूर्जिगाय न भगज्जनित्री वानस्पत्याग्रावानो घोटामकृतविष्णुन्वन्त परिवत्सरेणम् एका आस्ते प्रजस्वीरा वयं स्याम पतायोरजीणाम् इडा आजास्पदं घृतवत्सरस्वतीदं पितॄणां हविरास्याहं यत् इमानि उदिता सन्तामानि तेभिर्वयं मधुमन्तस्याम इडा आयास्पदं घृतवत्सरे घृपञ्जाता वेदप्रति हव्याग्रूभायां ये ग्राम्या पशवो विस्तरोपास्तेषां तप्तानां मयिरन्तिरस्तु आमा पुष्टे जपोटे जरात्रे देवानां समदोऽस्यामां पूर्णादर्वे परा आपतसुपूर्णा पुनरापातां सर्वान् यज्ञान् सम्भुञ्जते नमोर्जन्न आभाराम् आयमागन् संवत्सरपतेरेकाष्टके तवां सा न आयुष्पदीं प्रजान् रायस्फोटेन संसृज
ऋतोऽन्याचरुपदेनार्तवानतः आयनान् समा संवत्सरान् मातान् भूतस्य पदाये अर्तभ्यष्ट्वार्तवेभ्यो माद्भ्यस्संवत्सरेभ्यः धात्रे विधात्रे समृद्धे भूतस्य पताये इडाया जुह्वातो वयं देवान् घृतवाताय ग्रहानलभ्युतो वयं संवेशेमोपगो मातः एकाष्टकातपासादप्यमानाजजानगर्भं महिमानमिन्द्रं तेन देवाब्जासहन्त शत्रून् हन्तादस्यो नामभवत्सचीपतेः इन्द्रापुत्रे सोमपुत्रे दहिताज प्रजापतेः कामानस्माकं पूरय प्रतिगृह्णाहि नो हविः मुञ्चामित्वा हविषा जीवानायकमज्ञातयक्ष्मातुतराजयक्ष्मात् ग्राहिर्जग्राहयेद्येतस्या इन्द्राग्नि प्रमो मुक्तमेनं यदीक्षिता यदि वापरे एतो यदि मृत्योरजगन्नेद एवां तमाहारामिनिरुदैर्पस्थादस्पार्जमेनं सदसारदाय सहस्राक्षेण शतवीर्येण शतायोटा हविटाः आर्षमेणम् इन्द्रो यथेनं जलदो न याच्यति विश्वस्य दुरितस्य पारं सदन्ते एव सर्ववर्धमानोऽग्निष्टे गोपादिपावन्तः आयुर्जित्ते अतिहितं पराचैरापानप्राणपुनरादावेदाम् अग्निष्टदाः निरुडोदैर्पस्थात् तदात्मनि पुनराम् सदन्ते एव सर्वतो वर्धमानोऽग्निष्टे गोपाम् सदन्ते एव सर्वतो वर्धमान सदं हे एवन्तान् शतमो वसन्तान् इन्द्रो अग्निस्सावितायोटान् हविटाः आर्षमेणम् इन्द्रो यथेयं सदन्ते सदन्त इन्द्रो अग्निस्साविता बृहस्पतिस्तदायोटाम् हविटाः आर्षमेणम् प्रवेशतं प्राणापानावनड्वाः विवव्रजं व्याहाण्ययन्तु मृत्युभोजानाहुरिताराञ्छतम् इहेवस्तं प्राणापानो माप इहेवस्तं प्राणापानौ मापागातमितो युवं शरीरमस्यांगानि जरसे एव हतं पुनः जराये त्वापरे ददामि जराये निधूमामि त्वां जरात्वा भद्राणे स्तव्याहान्ययन्तु मृत्युभोजानाहुरिताराञ्छतम् अभित्वा आजनिमाहेतगामक्षणामि वरज्वा यस्त्वा मृत्युरभ्यधत्तजायमानं सुपासया तन्ते सत्यस्य हस्ताभ्यामुदा मुञ्चत बृहस्पतिः इहैव ध्रुवान्निमेनो मितालाङ्क्षेमे तिष्ठादिकृतमुक्षमाण तान् त्वा आचाले सर्वा वीरास्वीरा अरिष्टवीरा उपसञ्चारेव एव ध्रुवा प्रतिष्ठशाले स्वावति गोमाति सूनृतावति ऊर्जस्वति घृतवाति पयस्वच्चुच्छ्रायस्व महते दोभ्रगाय धरुण्या जाले बृच्छन्दापूति धान्य आत्वा वत्सोगामेदा कुमार आधेनवस्थायमा स्पन्दमानाः इमां जालां सविता वायुरिन्द्रो बृहस्पतिर्निमेनोतु प्रजानन् उक्षन्तोद्गामनुतो कृतेन भगो नो राजानकृषन्तानोतु मानस्य पत्नीशरणास्योना देवे देवेभिर्निमितास्यग्रे तृणं वसा आना समना असस्तुमधात्मभ्यं सह वेरन्रयिन्दाः अर्धेन स्थूणामधीरोहवं सोग्रो विराजन्नपावृङ्क्षशत्रून् माते एर्षण्णपसत्तारो गृहाणां जाले सदन्ते एवं शरदः सर्वा वीराः एमाङ्को मानस्तरुण वत्सो जगातः एमां पारिस्तकुम्भ आदध्नः कलसे रघुः पूर्णन्नारप्रभारकुम्भमेतं घृतस्य धारामृतेन सम्भृता इमां पात्रो नमृतेन समङ्धीष्टापूर्तमभिरक्षात्येनाम् इमा आपप्रभारां यक्ष्मणाचानेः गृहाणपप्रसेदां यमृतेन सहाग्निना यदः सम्प्रयतेरहावनादताहते तस्मादानद्योः नामस्तदा वो नामानसिन्धवः यत्प्रेटेतावरोणेन तात्सेभं समवल्गतां तदा आप्नोतिन्द्रो वो यतेस्तस्मादापो अनुष्ठनम् अपकामं स्यन्दामाना अवे वरदवोहिकम् इन्द्रो अवस्यक्तेभिर्देवेस्तस्माद्वारनामावोहितम् एको वो देवोऽप्यातिष्ठत्स्यन्दामाना यथावसम् उदानुषर्महेरिति तस्मादुदकमुच्यते आपो भद्रा कृतमिदाप आदरग्निनोमो बिभ्रत्याप इत्ताः
तीव्रोरजो मधुवृजामरङ्गमाम प्राणेन सह वर्चासागमेते आदित्पश्याम्यतवादृणोम्यामाघोषो गच्छति वाङ्मासां मन्ये भेजानो अमृतस्ततरि हिरण्यवर्णाद्रूपं यदावाह इदं वा आपो हृदायमयं मत्सरोतावरेः इहेत्थमेताजक्वर्हिर्यत्रेदं वेशयामिवः सम्भो गोष्ठेन चटदासं धैया संसुभूत्याम् अहर्जातस्तयन्नामतेन अवसंसृजामसि संवत्सृत्वर्यमासं पोषादं बृहस्पतेः समिन्द्रो योधानञ्जयोमये पुष्यते यद्वसु सञ्जग्माना अबिभुटेरस्मिन् गोष्ठे कारीटणेः उभ्रादे सौम्यं मध्वानमेव उपेतानां हे गावयेतानेहोसके एवुष्यताम् इहेवोत प्रजा आयध्वं मये संज्ञानमस्तु वः शिवो वो गोष्ठो भावतु दारिदाके एवुष्यताम् इहेवोत प्रजा आयध्वं मया वस्तं सृजामते मया गावो गोपातनासजध्वमयं वो गोष्ठा यः पोषयिष्णुः रायस्फोटेन बहुला भवन्तिर्जीवा जीवन्ति रूपावस्सदेम इन्द्रामहं वणिजं चोदयामि धन ऐतु पर एतानो अस्तु नुदन्नरा आदिं परिपन्थिनं मृगं च ईशानो धरदा अस्तु मह्यं ये पन्थानो बहवो देवयाना अन्तराद्या वा पृथिवी सञ्चरन्ति ते माधन्तां पयच कृतेन यथा क्रीत्वा धनामाहराणि युद्धेन अग्निक्षमानो घृतेन जुहोमि हव्यन्तरासे बलायां यावदेते ब्रह्माणा वन्दामान इमान् धियं तदेयाय देवीम् इमामग्ने शरणं मिमृतो नोजमध्वान मगामधूरं शरणो अस्तु प्रपणो विक्रयश्च प्रतिफलफलिनं मा कृणोतु इदं हव्यं तं विधानो दूरेदां शरणो अस्तु रथमुत्थीतं च येन धनेन प्रपणं चरामि धनेन देवाधनामिच्छमानः तस्मिन् म इन्द्रो च मादाधातु प्रजापातस्तविता सोमो अग्निः उपत्वा नमासा वयं होतर्वैश्वानरस्तुमः तन प्रजा स्वात्मसुगोषु प्राणेषु जागृहि विश्वाहा ते सदमिद्भारेमा स्वा एव तिष्ठाते जातवेदः रायस्फोटेन समिटावदन्तो माते अग्ने प्रतिवेशारिषाम ॐ भ्रातरग्निं भ्रातरिन्द्रं हवामहे भ्रातर्मित्रावरोणा भ्रातरश्विना भ्रातर्भगं पूषणं ब्रह्माणस्पतिं भ्रातः सोमामुतरुद्रं हवामहे भ्रातर्जितं भगामुग्रं हवामहे वयं पुत्रमदितेर्यो विधर्ताम् आध्रसिद्ध्यं मन्यामानस्तरश्चिद्राजा आचिद्यं भगं भक्षेत्याह भगप्रणेतर्भगसत्याराधो भगेमान्दियमुदा वातदन्नः भगप्रणो जनयगोभिरस्वैर्भगप्रणृभिर्नृवन्तस्याम उतेदानीं भगावन्तस्यामोतप्रापित्व उत मध्ये अह्नाम् उतोदीतो मघवन् सूर्यस्य वयं देवानां सुमतो स्याम भगा एव भगावाम् अस्तु देवस्तेन वयं भगावन्तस्याम तन्वा भग सर्व इज्जो हवेमि स नो भगपुर एताभावेह समद्धरा योजसो नमन्तदधिक्रावे वसुचाये पदाय अर्वाचेनं वासुविदं भगं मेरधामिवाश्वा वाजिन आवाहन्तु अश्वा आवतेर्गोमातेर्न उषासो वीरवाते सदा मुच्छन्तु भद्राः घृदन्तु आना विश्वनप्रवेना योऽयं पादस्वस्तिभिस्सदा नः क्षीरा इञ्जन्ति कवयो जुगावितन्वते पृथक् धीरा देवेटो संनजो विराजसृष्टिस्तभारा असन्नो नेदेयित्शृण्यः पक्वमायावत् लाङ्गालम्पे वीरवत्सुसेवं सोमसत्सारु उदिद्वापतुगामविं प्रस्थावत्रथवाहानं पीवारेञ्च प्रफर्यम् इन्द्रस्येतां निगृह्णाततां पूजाभिरक्षतु तानपयस्वतीदुहामुत्तरामुत्तरां समां सुनं सुफालावितो दन्तुभूमिं सुनङ्कीना सा अनोयन्तु वाहान् सुना आसीराः विजातोषामानादपिप्पला ऊटाधिकर्तमस्मै सुनं वाहा सुनन्नरः सुनङ्क्रोशतलाङ्गालं सुनं वारत्रावध्यन्तां सुनमस्त्रा
मुदिङ्गज सुनासीरेहस्मा मेजुषेत्थां यद्दिवि चक्रधुप्पयस्ते नेमामुपासिञ्चतं सीते वन्दामहे त्वार्वाचे सुभगे भव घृतेन सीता मधुना समक्ता विश्वैर्देवैरणो मता मरुद्भिः सानस्य देवजा साभ्या वा वृत्सोर्जस्वते घृतवत् पिन्वामानाम् इमाङ्खानां योटाधिं विरुधां बलावत्तमां यया आसपत्नीं बाधाते यया संविन्दते पतिम् उत्तानपर्णे च भाग्ये देवादूते सहस्वते सपत्नीं मे पराणुदपतिं मे केवालङ्कृधे न हि ते नामा जग्राहनो अस्मिन् रामसे पतौ परामेव पारावतं सपत्नीं गमयामसे उत्तराहमुत्तर उत्तरेदुत्तराभ्यः अधः सपत्नी याममाधारा साधाराभ्यः अहमस्मृतः मानाथो त्वमाससासहिः उभे सहस्वते भूत्वा सपत्नीं मे सहावहे अभिते एधान्तः मानामुपाते थान्तहि ईयसे मामनुप्रते मनो वत्सं गौरी वधावतु पथा वारी वधावतु संसीतम् इदं ब्रह्म संसीतं वीर्याहं बलम् संसेदं क्षत्रमजरामस्तु जिष्णुर्येषामस्मि पुरोहितः समहमेषां राष्ट्रं स्यामि समोजो वीर्याहं बलं वृष्यामि शत्रूणां बाहूननेनाहविडाहं नीचे पच्यन्तामधारे भवन्तु येन सूर्यं मघवानं पृतन्याने क्षणामि ब्रह्माणामित्रारुण्णायामि स्वानहं तीक्ष्णीयां च परशोरग्नेस्तीक्ष्णतारा उत इन्द्रस्य वज्रात् तीक्ष्णीयां सोजेषामस्मि पुरोहितः एषामहमायोधासं स्याम् येषां राष्ट्रं सुवीरं वर्धयामि एषां क्षत्रमजरामस्तु जिष्णुर्येषामस्मि एषां क्षत्रमजरामस्तु जिष्णुवे एषां चित्तं विश्वे एवन्तु देवाः उद्धर्षन्तां मघवन्वाजे नान्यद्वीराणां जजातामेतु घोषाः पृथग्घोषावलुलयक्केतुमन्त उदीरतां देवा इन्द्रज्येष्ठा मरुतो यन्तु सेनायां प्रेताजयाता नर उग्रावः सन्तु बाहवाः तीक्ष्णेनावो बलधन्वनोतोग्रायोधानबलानुग्रवाहवः अवासृष्टा परा आपदसरौ ये ब्रह्मा संसृते जयामित्रान् प्रपद्यस्व दृष्ट्येनां वरं वरं मामीनां मोच्छीकश्चन अयं देयो निरृत्विजो यतो जातो अरोचथाः तञ्जानन्नग्न आरोघाधानो वर्धयारयम् अग्ने अच्छा आवदेहनः प्रत्यङ्नः सुमना भव प्रणो यच्छवितां पते धनदा आसिनस्त्वं प्रणो यच्छत्वर्यमा प्रभग प्रबृहस्पतिः प्रदेवे प्रदसोन्नता आरेन्देवी दाधातु मे सोमन् राजा नमवासेऽग्निर्भिर्हवामहे आदित्यं विष्णुं सूर्यं ब्रह्माणं च बृहस्पतिं त्वन्नो अग्ने अग्निभिर्ब्रह्मा यज्ञं च वर्धय त्वन्नो अग्ने अग्निभिर्ब्रह्मा यज्ञं च वर्धय त्वन्नो देवदाता वैरयिन्दानाय चोदयाम् इन्द्रवायो वुभा वेह स्वः वेहः वामहे यथा नः सर्व इज्जनः सङ्गत्यां सुमना असद्दाना कामश्च नो भुवात् अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदयाम् वातं विष्णुं सरस्वतीं सवितारं च वाजिनं वाजस्य नु प्रासवे मातरं महीमते तन्नाम वचा साकरामहे वाजस्य नु प्रासवे तम्बा भूवि मेमा च विश्वा भुवानान्यन्तः उदाचित् सत्तन्तापेत प्रजारण्डैञ्जानः सर्वावीरं नियच्छ दुःख्रां मे पञ्चप्रदिशो दुःख्रामुर्वेर्याथा फलं प्रापेयं दर्वा आकोतेर्मना च हृदायेन च गोसनिं वाचामुदे यं वर्चासा माभ्युदेः आरुन्धां सर्वतो वायुस्त्वष्टापोषं दधातु मे स्वाहा
ये अग्नयो अप्स्वाहा अंतर्ये वृत्ते ये पुरुषे ये अस्मासु य आविवेजोटाधीर्यो वनस्पतिंस्तेभ्यो अग्निभ्यो हुतमस्त्वेतत् यस्सोमे अन्तर्योगोष्वन्तर्य आविष्टो वयस्तु यो मृगेषु य आविवेशद्विपदो यश्चतुष्पदस्तेभ्यो अग्निभ्यो हुतमस्त्वेतत् य इन्द्रेण सरथं जाति देवो वै स्वानर उत विश्वधाव्याः यं जोहावे विमृदानादतातहिं देभ्यो अग्निभ्यो हुतमस्त्वेतत् यो देवो विश्वाद्यमुकामा माहुर्यन् दातारं प्रतिगृह्णन्त माहुः योधीरशक्रपारिपुरदाभ्यस्तेभ्यो अग्निभ्यो हुतमस्त्वेतत् यं त्वाहोतारम्मनादापितं विदुस्त्रयो दश भौवनाः पञ्चामानवाः वर्चोधते यजते सुन्दतावतेतेभ्यो अग्निभ्यो हुतमस्त्वेतत् दिवं पृथिवीमन्वन्तरिक्षं ये विद्युता मनुसञ्चरन्ति ये दिक्ष्वान्तस्तेभ्यो अग्निभ्यो हुतमस्त्वेतत् हिरण्यपाणं च वेदारमिन्द्रं वरुणं मित्रमग्निं विश्वान् देवानङ्गीरसो हवामः इमं क्रव्यादं समयन्त्वग्निं शान्तो अग्निक्रव्याच्छान्तपूरुषरेषाणः अधो यो विश्वदाव्यास्तिङ्क्रव्यादामसे जमन् ये पर्वताः सोमापृष्ठ आपा उत्तान सीवारेः आदग्निस्ते ये पर्वतः सोमापृष्ठ आपा उत्तान सीवारेः वातपर्जन्य आदग्निस्ते क्रव्यादा मसीसमन्ने हस्तिवर्चतं प्रार्थतां बृहद्यसो आदित्याय तन्वः सम्बभूव तत्सर्वेदमाधुर्मक्षामेतद्विश्वे देवा अदितिस्सजोषाः मित्रश्च वरुणश्चेन्द्रो रुद्रश्चाचेतत् देवासो विश्वधायसस्ते माञ्जन्तु वर्चासां येन हस्ते वर्चासा सम्बभूव येन राजा मनुष्येष्वप्स्वा अन्तः येन हस्ते वर्चासा सम्बभूव येन राजा मनुष्येष्वप्स्वा अन्तः येन देवा देवतामग्र आयन्ते नमा मध्यवर्चसाग्ने वर्चस्विनं कृणु हस्तिवर्चसं प्रार्थतां बृहद्यतो आदित्याय तन्वः सम्बभूव तत्सर्वेदमाधुर्मक्षामेतद्विश्वे देवा अदितिस्सजोषाः मित्रश्च वरुणश्चेन्द्रो रुद्रश्चाचेतत् देवासो विश्वधायसस्ते माञ्जन्तु वर्चासां येन हस्ते वर्चासा सम्बभूव येन राजा मनुष्येष्वप्स्वा अन्तः येन देवा देवतामग्र आयन्ते नमां येन देवा देवतामग्र आयन्ते नमा मध्यवर्चसाग्ने वर्चस्विनं कृणु यत्ते वर्चो जातवेदो बृहद्भावत्याहुतेः यावत् सूर्यस्य वर्चा आसुरश्च च हस्मिनाः तावन्मे अश्विना वर्च आधत्तां पुष्कारसृजं यावच्चतस्रप्रेषश्चक्षुर्यावत् समश्नुते तावत् समयत्विन्द्रियं मयि तद्धस्तिवर्चसं हस्ति मृगाणां जगदामतिष्ठावान् बभूवहि तस्य भगे एनवर्चा साभिषञ्चामीमामहम् एनावेहद्बभूवीथ नासयामासीतात्वत् इदं तदन्यत्तत्वदपादूरे निदध्मदे आतेजो निङ्गर्भा एतुपमान् बाणा इवेषुधिम् आवीरोऽत्र जायतां पुत्रस्ते ददामास्यः पुमान् पुत्रो जायते पुमान् सम्पुत्रं जानयतं पुमाननो जायतां भवाजपुत्राणां माता जातानां जनयाश्च जाने यानि भद्राणि बीजान् नृटभा जनयन्ति च दिवश्चां शृणोमि ते प्राजापत्यमायोनिं गर्भा एतदे विन्दस्वत्वं पुत्रन्नारि यस्तभ्यं समसच्छमुतस्मै त्वं भवां यासाञ्जो पिता पृथिवी माता सा पुत्रो मूलं वीरुधां बभूव तास्त्वा पुत्रविद्या आयते विप्रावन्तोटाधयः पयस्वते रोटाधय पयस्वन्मामकं वचाः अथो पयस्वते नामाभारे हंसाः स्त्रितः वेदाहं पयस्वन्तं चकार धान्यं बहु संभृत्वा नामयो देवस्तं वजंहावामहे यो यो अयज्वनो गृहे इमाया पञ्चप्रदिशो इमायाः पञ्चप्रदिशो मानवे पञ्चकृष्णजाः कृष्णे चापं नदेरे वेहस्पादं समावाह उदुत्सं शतधारं सहस्राधारमक्षेदं
एवास्माकेदं धान्यम् सहस्राधारमक्षेदं शताहस्तसमाहार सहस्रहस्तसङ्कीर कृतस्य कार्यस्य चेहस्पातं समावाह तिस्रो मात्रा गन्धर्वाणां चतस्रो गृहपत्न्याः तासां यास्फादमत्तामादयात्वा विमोचामदे उपोहश्च समूहश्च क्षत्तारो उपोहश्च समूहश्च क्षत्तारो ते प्रजापते ता विहवाहतां स्फातं बहुं भूमान मक्षीदम् उत्तुतस्थोत्तोदमाद्रोधास्तया नेस्वे इडुक्कामस्तया भीमादया विद्यामित्वा हृदि आधिपर्णां कामादल्या विषं सङ्कल्पकल्मलां तां सुदन्नतां कृत्वा कामो विद्यदत्त्वा हृदि आधिपर्णां कामादल्यामिषं सङ्कल्पकल्मलां तां सुदन्नतां कृत्वा कामो विद्यदत्त्वा हृदि या प्लीहानं चोटजाति कामस्येषस्तु सन्नतां प्राचीनपक्षाव्यो राजुष्कास्य प्राचीनपक्षाव्यो तया विद्यामित्वा हृदि सुचा विद्राव्यो रेजुष्कास्याभिदर्पमां मुदुन्नमन्निक्केवाले प्रियभाजन्यनो व्रतम् आजामित्वाजन्यपरे मातरथो पितुः यथा मम क्रतापसो मम चित्तमुपायासे व्यस्ये मित्रावरणो हृदश्चित्तान्यस्थितम् अधे नाम कृतं कृत्वा ममैव क्रोणतं वसे ये हेस्यांस्थ प्राच्यान्तते ये हेस्यांस्थ प्राच्यान्तते तयो नाम देवास्ते राम्बो अग्निरटावः तेनो मनोहतेनोऽधिब्रूत तेभ्यो स्वाहा ये हेस्यांस्थ दक्षिणायां दिस्या विश्वो नाम देवास्ते राम्बकाम इडावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा ये हेस्यांस्थ प्रतीच्यां दशमे राजा राम देवास्तेनाम्बो देनाम्ब आप इषावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा ये हेस्यांस्थोदीच्यां प्रविध्यन्तो नाम देवास्तेनाम्बो वाद इडावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा ये हेस्यांस्थध्रुवायां दशनीलिम्बा नाम देवास्तेनाम्ब ओडाधिरिडावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा ये हेस्यांस्थध्रुवायां दशनीलिम्बा नाम देवास्तेनाम्ब ओडाधिरिडावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो भो नमस्तेभ्यो वस्वाहा ये हेस्यांस्तोर्ध्वायां दिश्यवस्वन्तो नाम देवास्तेनाम्ब बृहस्पतिरिडावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा प्राचीदयज्ञनधीपतिरचतो रक्षतादित्या इडावः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षद्रभ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं वयं विष्णुस्तं भोजम्भे दद्मः दक्षिणादिगिन्द्रोऽधिपतिस्तरश्च राजे रक्षिता पितर इडावः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षद्रभ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं वयं विष्णुस्तं भोजम्भे दद्मः प्रजेदिग्वरुणोऽधिपतिप्रदा गोरक्षतान्नमिडावः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षद्रभ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं वयं विष्णुस्तं भोजम्भे दद्मः उदयेदिक्सोमोऽधिपतिस्वदो रक्षता च निरटावः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षद्भ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं वयं विष्णुस्तं भोजम्भे दद्मः ध्रुवादिग्विष्णुरधिपतिकल्माडग्रीवो रक्षता वीर्ध इडावः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षद्भ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं विष्णुस्तं भोजम्भे दद्मः ऊर्ध्वादिग्बृहस्पति रथेपतिस्वित्रो रक्षिता वर्णमिडावः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षद्भ्यो नम इडभ्यो नमायेभ्योऽस्तु सङ्कल्पमानं प्रकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयोवसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान्
సంభాంజ్యోతిష్మాగస్తేజస్వానాదభగ్స్తపన్నభితపన్నే రోచనో రోచమాన శోభన శోభమాన కళ్యాణ. జయలక్ష్మీ వరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివౌమా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివౌమా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివౌమా పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవౌమా ఏలేవు లోకములు మమ్మేలవౌమా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివౌమా చందురుతోడ పుట్టిన సంపదల మెరుగవు కందువ బ్రహ్మల కాచే కల్పవల్లివో చందురుతోడ పుట్టిన సంపదల మెరుగవో కందువ బ్రహ్మల కాచే కల్పవల్లివో అందిన గోవిందునికి అండని తోడు నీడై అందిన గోవిందునికి అండని తోడు నీడై ఉందానవు మా
देवान्नोपादशते कैदङ्कस्मादात् कामकाम आयादात् कामो दाता कामप्रतिगृहीता कामस्तमुद्रमा विवेशां कामेन त्वा प्रतिगृह्णामि कामैतत्ते भूमिष्ठा प्रतिगृह्णातन्तरिक्षमिदं महतोमहं प्राणेनमात्मनामा प्रजया प्रतिगृह्य विराधिषि सहृदयं सामनस्यम् ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
చల్లగా చింక చూపుల చెలియ చేత మదనుని చేత ఇంకానతనిని మోహించజేయగను చింక చూపుల చెలియ చేత మదనుని చేత ఇంకానతనిని మోహించజేయగను అతివ జౌవనము రాయలకు